श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं सप्तचत्वारिंशः सर्गः। तस्मिन् प्रविष्टे लङ्कायां कृतार्थे रावणात्मजे राघवं परिवार्यात ररक्षुर्वानरर्षभाः हनुमानङ्गदो नीलः सुषेणः कुमुदो नलः गजो गवाक्षः पनसः सानुप्रस्थो महाहरिः जाम्बवान् ऋषभः सुन्दो रम्भशतबलिः पृतुः व्यूढानीकाश्च यत्ताश्च द्रुमानादाय सर्वतः वीक्षमानादिश सर्वास् तिर्यङ्गूर्ध्व च वानराः तृणेष्वपि च चेष्टत्सु राक्षसा इति मे निरे रावणश्चापि संहृष्टो विसृज्येन्द्रजितं सुतम् आजुहाव तत सीता रक्षणी राक्षसीस्तदा राक्षस्यास्निस्त्रिजटा चापि शासनाम् शासनात् अमुपस्थिताः तावुवाच ततो हृष्टो राक्षसी राक्षसाधिपः हता विन्द्रजिता ख्यात वैदेह्या रामलक्ष्मणौ पुष्पकं तत्समारोप्य दर्शयद्वं रणे हतौ यदाश्रयाद वष्टब्दा नेयं मामुपतिष्ठते यदा श्रयादवष्टब्दा नेयं मामुपष्टिते मामुपतिष्ठते सोऽस्या भर्ता सह भ्रात्रा निहतो रणमूर्धनि विनिर्शङ्का निरुद्विग्ना निरपेक्षा च मैथिली मातुपस्तास्यते सीता सर्वाभरणभूषिता अद्य कालवशं प्राप्तं रणे रामं स लक्ष्मणम् अवेक्ष्य विनिवृत्ता सा चान्यां गतिमपश्यति अनपेक्षा विशालाक्षी मातुपस्तास्यते स्वयं तस्य तद्वचनं श्रुत्वा रावणस्य दुरात्मनः राक्षस्यस्तास्तते त्युक्त्वा जग्मुर्वै यत्र पुष्पकं ततः पुष्पकमादाय राक्षस्यो रावणाज्ञया अशोकवनिकास्तां तां मैथिलीं समुपानयन् तामादाय सुराक्षस्यो भर्तृशोकपराजितां सीतामारोपयां सुर्विमाणां पुष्पकं तदा ततः पुष्पकमारोप्य सीतां त्रिजटया सह जग्मुर्दर्शयितुं तस्यै राक्षस्यो रामलक्ष्मणौ रावणश्चारयामास पताकाध्वजमलिनीं प्रावोषयत हृष्टश्च लङ्कायां राक्षसेश्वरः राघवो लक्ष्मणश्चैव हतावीन्द्रजितारणे विमानेनापि गत्वा तु सीता त्रिजटया सह ददर्श वानराणां तु सर्वं सैन्यं निपातितं प्रहृष्टमनसश्चापि ददर्श पिशिताशनान् वानरान् चाति दुःखार्तान् रामलक्ष्मणपार्श्वतः ततः सीता ददर्शोभौ शयानौ शरतल्पगौ लक्ष्मणं चैव रामं च विसंज्ञौ शरपीडितौ विध्वस्तक वचौ वीरौ विप्रविद्धशरासनौ सायकै सायकैश्चिन्न संवागौ सर्वाङ्गौ शरस्तम्भमयौक्षितौ तौ दृष्ट्वा भ्रातरौ तत्र प्रवीरौ पुरुषशभौ शयानौ पुण्डरीकाक्षौ कुमाराविव पावकी शरतल्पय गतौ वीरौ
तथा भूतौ नरर्षभौ दुःखार्तौ करुणं सीता सुभृशं विललापः भर्तारमनवद्याङ्गी लक्ष्मणं चासिते क्षणा प्रेक्ष्यपांसुषु चेष्टन्तौ रुरोदजनकात्मजा सबाष्पशोकाभिहता समीक्ष्य तौ भ्रातरौ वेदसुतप्रभावौ वितर्कयन्ती निधनं तयोः सा दुःखान्विता वाक्यमिदं जगाद इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे सप्तचत्वारिंशः सर्गः।